श्री दुर्गा सप्तशती पाठ अथवा चण्डी पाठ विशेष गरेर नवरात्र नवदुर्गामा पाठ गर्ने गरिन्छ। तर प्रत्येक घरमा प्रत्येकले बिहान शुभ प्रभातमा दुर्गा सप्तशती पाठ गर्नाले स्वस्ति शान्ति समृद्धि मिल्ने विश्वास रहेको छ र क्लेश हरण दुःख हरण दारिद्र्य हरण पनि हुने विश्वास रहेको छ। त्यसैले आज श्री दुर्गा सप्तशती पाठ म पनि गर्न जाँदैछु। तपाईहरूले सुन्नुभयो भने पनि यसले मनमा एकदम स्वस्ति शान्ति समृद्धि मिल्दछ। ओम श्री दुर्गाय नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। ध्यानम्। खड्गं चक्र गदेषु चाप परिगान् शूलम्बुशुण्डिं शिरः शङ्खं सन्ददतिं करस्त्रिनयनं सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ त्वप्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। विनियोगः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्स्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ओम नमः चण्डिकायै। ओम एं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनु कथ्यतेष्टमः निशामय तदुत्पत्तिं युष्टराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत्समस्ते चितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्रान्युरसान् बभूवुः शत्रवो भूपः कोलाविध्वंसिनस्तदा तस्य तैरभवद् युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिविर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः सह महाभागैस्तैस्तदा प्रबलार्भिः अमात्यैर्बलैर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगयाव्याजेन हृतस्वाम्य स भूपतिः एकाकी ह्वयमारुह्य जगाम गहनं वनं स तत्राश्रममद्राच्छिद्विजवर्यश्च मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वै पालितं पूर्वं मया हीनं पुरं हि तत् मद्वृत्तैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे सुरुहस्ति सदा मदः मम वैरिवशं यातः कानभोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं त्यज्य कुर्वन्त्यन्यमहीवृताम् असम्यग्व्यष्टिलस्तैस्तैः कुर्वद्भिः सततं व्ययं संचितसोऽतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शस सपृष्टस्तेन कस्त्वं भू हेतुश्चागमनेत्रकः शशोक इव कस्मात् त्वं द्रुमना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्यः प्रशयावनतो नृपं वैश्योवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनिर्दारैर्पुत्रैरादाय मे धनं वनमभ्यागतो दुःखिः निरस्तश्चाप्तबन्धुभिः सोऽहं न विद्मे पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेम मक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्तः किं नु मे सुता राजोवाच यैर्निरस्तो भवान् लुब्धैर्पुत्रैदारादिभिर्धनैः तेषु किं भवते स्नेहमनुबध्नाति मानसं वैश्योवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यै संत्यज्य प्रतिस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते
करोमि किं यन्वमनस्ते स्वप्रतिसुनिष्ठुरं। मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनि समुपस्थितौ समार्धीनां वैश्वशौ स च पार्थिवसत्तमः। कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कतः काश्चित् चक्रतुर्वैश्य पार्थिवौ। राजोवाच भगवस्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत्। दुःखाय यन्मे मनसः स्वचित्तायत्ततां विनः। मम त्वं गतराजस्य राज्याङ्गे स्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिषत्तम। अयं च निकृतपुत्रैर्दारैर्भृत्यैस्तथोज्झित स्वजनेन च संत्यक्तस्ते सुहार्दी तथाप्यति। एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ। तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिर्वाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभाग यान्ति चैवं पृथक् पृथक्। देवान्धा प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजः सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः। ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत् तथोभयो। ज्ञानेऽपि सति पश्यैतान् पतङ्गान् छावचंचुषु कणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा। मनुषा मनुजा व्याघ्र साभिलाषा सुतान् प्रति कणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा। मानुषा मनुज व्याघ्र साभिलाषः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतां किं न पश्यसि। तथापि ममतावर्ते मोहगर्ते निपातितः महामाया प्रभावेण संसारस्थितकारिणा। तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पते। महामाया हरिश्चैषा तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। तया विसृज्यते विश्वं जगदेतच्चराचरं। सैषा प्रसन्ना वरदा निर्णां भवति मुक्तये। सा विद्या परमा मुक्तेर्हेतुभूता सनातनी। संसारबन्धहेतुश्च स्वैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्यां च किं द्विज। यत्प्रभावा च सा देवी यत्स्वरूपा युदुद्भवा तत्सर्वं श्रोतुमिच्छामि ततो ब्रह्मविदां वर। ऋषिर्वाच नित्ययुवा सा जगन्मूर्तिस्तया सर्वमिदं ततं। तथापि तत्समुत्पत्तिर्बहुधा सूर्यतां मम। देवानां कार्यसिद्ध्यर्थ माभिर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिन्द्रां यथा विष्णुर्जगत्वे कारणविकृते आस्तीर्य शेषमभजत् कल्पान्ते भगवान् प्रभुः। तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। सा नाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापतिः। दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टाव योगिनीन्द्रां तामेकाग्रहृदयस्थितः। विबोधनार्थाय हरेर्हरि नेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निन्द्रां भगवतीं विष्णु रतुलां तेजसः प्रभु। ब्रह्मोवाच त्वं स्वहा त्वं स्वधा त्वं हि वषट्कारः स्वरात्मिका। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा। तोयैतद्धार्यते विश्वं तोयैतत्सृज्यते जगत्। तोयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संसृतिरूपान्ते जगतोऽस्य जगन्मये।
महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं सृष्ट्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिं त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिधायुधा सौम्या सौम्यतरशेष सौम्यभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सद्वसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वर विष्णुः शरीरग्रहण महमीशान एव च कारितास्ते यतुस्तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वरुदारैर्देवी संस्तुता मोहयितौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च कृतामस्य हन्तुमेतौ महासुरौ ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णुः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयना ततः सद्दृशे च तौ मधुकैटवौ दुरात्मना मतिवीर्य पराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभु तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तौ व्रियतामिति केशवम् श्रीभगवान् उवाच भवेता मध्यमे तुष्टौ मम भवद्यावुवावपि किमन्येन वरेणात्र यथावद्विवृतं मया ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यं गदितो भगवान् कमलक्षणा आवां जहीन यत्रोर्वी सलीलेन परिप्लुप्ता ऋषिर्वाच तथेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयो एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ॐ श्रीमार्कण्डेय पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। ॐ ध्यानम् अच्छस्रकपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टासुराभाजनं शूलं पाशसुदर्शने च ददतिं हस्तैः प्रभालप्रभां सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् देवासुरमभूद्युग्धं पूर्णमब्दं शतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् निन्द्रोऽभून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रैष गरुडध्वजौ यथावृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशः कथयामासुर्देवाविव वविस्तरं सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचिरन्ति यथा मर्त्या महिषेण दुरात्मनाम् एतद्वः कथितं सर्वममरारिव चेष्टितं शरणं वः प्रसन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटिकुटिलाननौ
ततोऽतिकोपपूर्णस्य चक्रिणो वदना ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां च युवदेवानां शक्रादीनां शरीरतः निर्गतं सुमहतेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्तं तदभुन्नारी व्याप्तलोकत्रयं त्रिषा यदवुच्छाम्भवं तेजस्तेन जायत तन्मुखम् यां येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुव ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्तः सम्भूतः प्रजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययुस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां शम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्यमुदं प्रापुर मरामहिषार्दिता शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधी वज्रमिन्द्रः समुत्पाद्य कुलीशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावदात् गजात् कालद्दण्डाद्यमोद्दण्डं पासां चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा वेद्यं च दंसनम् अम्लाना पङ्कजां मालां शिरस्यूरसि चापराम् अदद्दज्जलधिस्तस्यै पङ्कजं चाति शोभनम् हिमवान् वाहनं सिंह रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चै साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापुरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभु सकलालोका समुद्राश्च सकम्पिरे चचालवसुधा चेलु सकलाश्च महीधरः जयति देवाश्च मुदा तामुचुः सिंहवाहिनीं तुष्टुबुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यः ममरारयः सन्नद्धाखिलसैन्यास्ते समुतस्थुरुदायुधः अहा किमेतदधि क्रोधा भाष्यमहिषासुरः अभ्यदावत तं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयं त्रिषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्जानिः स्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिभिगन्तरं महिषासुरसेनानि शिशुराख्यो महासुरः युयुधे चामरश्चान्यै चतुरङ्गबलान्वितः रथनामयुतैः षड्भिरुदग्राख्यो महासुरः
अयुध्यतायुतानां च सहस्रेण महाहनु 50 नियुतै रशिलोमा महाशुरः अयुतानां सतैः षड्भिर्वास्कलो युयुधे रणे गजवाजी सहस्रौघै रनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्ययुतानां च 50 विरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागहयैर्वृतः युयुधु संयुगे देव्या सह तत्र महासुरः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून् महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तेभिर्मुसलैस्तथा युयुधु संयुगे देव्यः खड्गैः परशुपट्टिशैः केचिच्च चीक्षिपुशक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुः प्रचक्रुमु सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणिः अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमुचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोद्धतशटो दिव्यावाहनकेशरी चचारासुरसैन्येषु वनेष्वीव हुतासनः निःश्वासान्मुमुश्चेयाश्च युध्यमाना रणेऽम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासिपट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबिम्हृता आवादयन्तपट्टहान् गणाः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतसो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भूपिपाशेन बदध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपाशैस्तथा परे विपोथिता निपातेन गदया भुवि सेरते बेमुश्च केचिद्रुद्रीरं मुसलेन भृशं हता केचिन्ना पतिता भूमौ भिन्नः शूलेन वक्षसि निरन्तरः सरोघेण कृता केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनः केषांश्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे श्रीरांसि पेतुरन्येषा मन्ये मध्ये विदारितः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वचिचरणः केचिद्द्विधा कृतः छिन्नेऽपि चान्यशिरसि पतितः पुनरुत्थितः कवन्दायुयुधुर्देव्या गृहीतपरमायुधा न नृतुश्चाप्सरे तत्र युद्धे तुर्यलयाश्रितः कवन्दाश्चिन्नशिरसः खड्गशक्त्युष्टिपाणयः तिष्ठतिष्ठेति भासन्तो देवी मन्ये महासुरः पातितैरथनागास्वै रसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्स महारणः शोणितौघा महानद्यः सद्यस्तत्र प्रसुस्रुवु मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्नेच्छयं यथा वह्निस् तृणदारु महाचयं सचसिंहो महानाद मुत्सृजन्धुतकेसरः शरीरव्योमरारेण मसूनीव विचिन्वती देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुसुरदेवः पुष्पवृष्टिमुचो दिवि ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयः अथ तृतीयोऽध्यायः ध्यानम् उद्यद्भानुसहस्रकान्तिमरुण क्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामवीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद् वक्त्रारविन्दश्रियं देवीं बद्धहिमां सुरत्नमुकुटां वन्दे रविन्दस्थिताम् ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानिश्चिच्छुरः कोपाद्ययौ योद्धु
मथाम्बिकां स देवीं सर्वर्षेण ववर्षः समरे सुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्या छित्त्वा ततो देवी लीलयैव सरोत्करान् जघान तुरगान् बाणैर्यन्तारं चैव वाजिनाम् चिच्छेद च धनुः स्वध्यो ध्वजं चाति समुत्सृतं विव्याध चैव गात्रेषु छिन्वधन्मानमाशुगैः स छिन्वधन्वा विरथो हताश्वो हतसारथिः अव्यदावत तां देवी खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगानभुजे सभ्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिमाम्बरात् दृष्ट्वा तदा पतत्शूलं देवीशूलममुञ्चत तत्शूलं स तथा तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगाम गजारूढस् चामरः स्त्रीदशार्दनः सोऽपि शक्तिं मुमुचाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपातितां दृष्ट्वा क्रोधसमन्वितः चिच्छेब चामरः शूलं बाणैस्तद्विषाच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चस्त्रीदशारिणा युद्धमानौ ततस्तौ तु तस्मान्नागान् महिं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रशरणे देव्या शैलावृक्षादिविर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गता पातैश्च चूर्णयामास चोद्धतं वाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्य मुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिना कायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरीर्निन्ये यमक्षयम् एवं संक्ष्यमाणे तु स्वसैन्ये महिषासुर माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण खुरछेपैस्तथा परान् लाङ्गुलताडितांसान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीक मध्यधावत सोऽसुरः सिंहन्तुं महादेव्यः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः कुरछुण्डमहीतलः शृङ्गाभ्यां प्रपतानुश्चाश्चिक्षेप च ननाद च वेगभ्रमणविच्छुण्णा महीतस्य व्यसिर्यत लाङ्गुलेन हतश्चाब्धिः प्लावयामास सर्वतः धृतशृङ्गाभिभिन्नाश्च खण्डं खण्डं ययुर्धनः श्वासानिलास्तः सत्तसो निपेतुर्नभसोचलः इति क्रोधसमदमात मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तदवधाय तदाकरोत् सा चित्वा तस्य वै पाशं तम्बबन्धं महासुरं तत्याज माहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत् सद्यो यावत्तस्याम्बिका शिरः छिन्नति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेदसायकैः तं खड्गः चर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो माहासुरो भूयो माहिषं स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं
पपौ पुनः पुनश्चैव जहासारूढलोचना ननर्द चासुरः सोऽपि बलवीर्यमदुद्धत भीषणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितास्तेन चूर्णयन्ती सरोत्करैः उवाच तं मद्दोद्धतमुखरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेत्यैव गर्जिष्यन्त्यासु देवताः ऋषिर्वाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेन मताडयत् ततः सोऽपि पादाक्रान्तस्तया निजमुखा ततः अर्धनिष्क्रान्त एवासीद् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यननाश तत् प्रहर्षं च परं जग्मुः सकला देवतागणः तुष्टुबुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणः। ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयः अतः चतुर्थोऽध्यायः। ध्यानम् ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करिरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जायाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामही। ॐ ऋषिर्वाच सक्रादयसुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिवले च देव्या तां तुष्टुभुः प्रणतिनं रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहा देव्या यया तदमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकाखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विददातु शुभानिशानां यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मा हरस्य नहि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चासु भवयस्य मतिं करोतु या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नतास्मः परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाबहेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुचार्यसे त्वमत एव जनहि स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसेषु नियतीन्द्रियत्वत्वसारै मोक्षार्थिभिर्मुनिभिरस्त समस्तदोषैर्वेद्यासि सा भवती परमा हि देवी शब्दात्मिका सुविमलर्घ्यजुषां निदान मुद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैक कृतादिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा ईषत्सहा सममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहित मातरुषा तथापि वक्त्रं विलोक्य सहिसा महिषासुरेण दृष्ट्वा दुदेवि कुपितं भृगुटीकराल मुद्यच्छ शाङ्कसदृशच्छवियन्न सद्य
प्राणान् मुमुच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान् कृदर्शनेन। देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि। विज्ञातमेतदधुनैव यदस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषां येषां चिनचसि दीदति धर्मवर्ग। धान्यस्त एव निवृत्तात्मजवृत्त्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना। धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृति करोति। स्वर्गं प्रयाति च ततो भगवती प्रसादाल् लोकत्रयेऽपि फलदाननुदेवि तेन। दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्ते स्मृता मतिमतीव शुभां ददासि। दारिद्र्य दुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम्। संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी। दृष्ट्वैव किं न भवति प्रकुरुति भस्म सर्वासुरा नरिषु यत् प्रहिणोषि शस्त्रम्। लोकान् प्रयान्तुरिवपुः शस्त्रपूता इत्थं मतिर्भवति तेषु हितेषु साध्वी। खड्गप्रवानिकरविस्फुरणैस्तथोग्रही शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम्। यन्नागता विलयमं सुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत्। दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथेतदविचिन्त्य मतुल्यमन्यैः। वीर्यं च हन्त्रिहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम्। केनोपमा भवतु यस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र। चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समुरमूर्धनितेऽपि हत्वा। नेतादिवं रिपुगणा भयमप्यपास्तामस्माकमुन्मदसुरारिभवं नमस्ते। शूलेन पाहिनो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापज्ञानीस्वनेन च। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्य विचिरन्ति ते यानि चात्यर्थघोराणि तयि रक्षास्मास्तथा भुवम्। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवशृङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषिर्वाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगदां धात्री तथा गन्धानुलेपनैः। भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान्। देव्युवाच ब्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितं। देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिद् वशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः। यदि चापि वरो देयस्त्वयस्माकं महेश्वरी संस्मृता त्वं नो हिंसेथः परमापदः। यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यस्त्यमलानने तस्य वितर्दि विभवैर्धनदारादिसम्पदां हृदयस्मत्प्रसन्ना त्वं भवेथः सर्वदाम्बिके। ऋषिर्वाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप। इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देव शरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरदेहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। अथ पञ्चमोऽध्यायः ध्यानम्। ॐ घण्टासुलहलानि शङ्खमुचले चक्रं धनुःशायकं हस्ताब्जर्दधतिं घनान्तबिलसच्चितां सुतुल्यप्रभां। गौरीदेह समुद्भवां त्रिजगता माधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भाति दैत्यार्दिनीम्। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता
अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं श्रीमहासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ॐ क्लीं ऋषिरुवाचः पुरा शुम्भनिशुम्भाभ्यां मसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृतामदबलाश्रयात् तावेव सूर्यतां तद्वद् दधिकारां तथैन्दवं कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्बह्निकर्म च ततो देवा विनिधुर्ता भ्रष्टराज्यः पराजिता हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवी संस्मरन्ते पराजितां तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतास्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्रै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याणे प्रणतां वृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः नैऋत्यै बिभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यादिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विश्वमायेति साब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विश्वमायेति साब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै दिव्यै नमो नमः चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः
स्तुतासुरै पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिने सुसेविता करोतु सा न शुभहेतुरीश्वरी शुभान्यभद्रान्यभिहन्तु चापदः या साम्प्रतां चोद्ददैत्यतापितैः रश्माभिरी सा च सुरैर्नमिष्यते या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययुतो ये जाह्नव्या नृपनन्दन सा ब्रुवीतान् सुरान् शुभ्रुर्बद्भिः स्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रुवीच्छिवः स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यस्तस्याः पर्वत्यानि हि श्रिताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिका परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ती हिमाचलं नैव तात्रिक क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृहतां चासुरेश्वर स्त्रीरत्नवती चार्वङ्गी द्योतयन्ती दिवसत्रिषा सा तु तिष्ठति दैत्रेन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजस्वादिनि मयि प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे एवरातः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैः श्रुवाहयः विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद् वेदसोद्भूतं निधिरेष महापद्मः शमानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्राभि तिष्ठति तथायं शयन्नवरो यः पुराशित् प्रजापतेः मृत्योरुत्क्रान्तिदानाम शक्तिरीश त्वया हृता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजायतः बह्निरपि ददौ तुभ्यमग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तानि हृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैले देशे तिशोभने सा देवी तां ततः प्राह स लक्ष्मणं मधुरया गिरा दूतुवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वर दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारिः स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगः यज्ञभागानहं सर्वा नुपश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हित्वा देवेन्द्रवाहनम् क्षीरोदमथनोद्भूतमश्वरत्नं ममामरैः उच्चैस्रवसंसज्ञः तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्यैव शोभने स्त्रीरत्नभूता त्वं देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमम् भज त्वं चञ्चलापाङ्गी रत्नभूता शिवय्यतः परमैश्वर्यमतुलं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। ऋषिर्वाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भवती भद्रा ययेदं धार्यते जगत्। देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुर
मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु। दूतुवाच अवलिप्तासि मयूवं त्वं देवी ब्रूहि ममाग्रतः। त्रैलोक्य कः पुंसात्तिष्ठदग्रे शुम्भ निशुम्भयो। अन्येषामपि दैत्यानां सर्वे देवा नवयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका। इन्द्राद्याः सकला देवास्तथुर्येषां न संयुगे शुम्भादीनां कथंस्तेषां स्त्रीपर्यास्यसि सन्मुखम्। सा त्वं गच्छ मयैवोक्ता पार्श्वशुम्भ निशुम्भयोः केशाकर्षण निर्धूता गौरवामागमिष्यति। देव्युवाच एवमेतद्बलि शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा। सा त्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत्। ओम श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये दिव्यादूत संवादो नाम पंचमः। ओम हरये नमः। ओम श्री दुर्गायै नमः। अथ षष्ठोऽध्यायः ध्यानम्। ओम नागादिस्वरविष्टरां फणिफणोत्तं सोरुरत्नावली भास्वदेहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिर्वाच इत्याकर्ण्यवचो दिव्यः सदुतोमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यमार्कन्यासुरराट ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं। हे धूम्रलोचनासु त्वं स्वसैन्यपरिवारितः तामानय बलाद्दुष्टां केशाकर्षणव्यूहलां तत्परित्राणदः कश्चिद्यतीवोत्तिष्ठते परः सहन्तव्योऽमरो वापि यक्षो गन्धर्व एव वः। ऋषिर्वाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः व्रीतः षष्ट्यासहस्राणमसूराणां द्रुतं ययौ। स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैः प्रियाहीति मूलं शुम्भनिशुम्भयोः। न चेत् प्रत्याद्य भवति मद्भर्तारमुपैष्यति। ततो बलान्नयां ये स केशाकर्षणव्यूहलां। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिर्वाच इत्युक्तः शोभ्यदावत् तामसूरो धूम्रलोचनः हुङ्कारेणैव तं भस्म शाचकाराम्बिका ततः। अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्ष सायकैस्तीक्ष्णैस्तथा शक्ति परस्वदैः। ततो धूतसटः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या श्ववाहनः कांश्चित् करप्रहारेण दैत्यनाशेन चापरान् आक्रम्य चाधरेणान्यान् सजघान महासुरान् केषांश्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसे कृतवान् पृथक् विच्छिन्ना बाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठा दन्नेषां धुतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसारिणा देव्या वाहनेनातिकोपिनां श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च चैतं कृत्स्नं देवी केसरिणा ततः चुकोप दैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशे स्वाकृष्य वध्वा
वा यदि वः संशयो युधि तदा शेषायुधैः शर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ॐ श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भनिशुम्भसेनानि धूम्रलोचनवधो नाम षष्ठः। अथ सप्तमोऽध्यायः। ध्यानम्। ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमधां चित्रकोद्भासिभालाम्। ॐ ऋषिर्वाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमः चतुरङ्गबलोपेताययुरभ्युद्यतायुधः ददृशुस्ते ततो देवी मे सद्दासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने। ॐ ऋषिर्वाच आज्ञप्त्यास्ते ततो दैत्याश्चण्डमुण्डपुरोगमः चतुरङ्गबलोपेताययुरभ्युद्यतायुधः ददृशुस्ते ततो देवी मे सद्दासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने। ते दृष्ट्वा तां समादातु मुद्यमं चक्रुरुद्यतः आकृष्टा चापासिधरास्तथान्ये तत्समीपगः ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा भ्रुकुटीकुटिला तस्या ललाटफलका द्रुतं कालीकरालवदना विनिष्क्रान्ता क्षिपासिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपी चर्मपरिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सावेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् पाषाणैर्ग्राहाङ्कुशग्राह्यो धघण्टान् समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगै रथं सारथिना सह निक्षिप्य वक्त्रे दशनैर्शर्वयन्त्यतिभैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महस्त्राणि तथासुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वं सुराणां दुरात्मनां ममर्दा भक्षयश्चान्यान् नन्याश्चात्ताडयत्तथा असिना निहता केचित् खट्वाङ्गताडितः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वं मसुराणां निपातितं दृष्ट्वा चण्डो विबुद्राव तां कालीमतिभीषणां सरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि शुबहूनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालवक्त्रान्त्र दुर्दर्शः दशनज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनाशिनाच्छिनत्
अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तामप्यपातयद्भूमौ सा खड्गाभिहतं वृषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह चण्डाट्टः समिश्र्य मभ्यत्य चण्डिकाम् मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिर्वाच तवानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माश्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। ॐ श्रीमार्कण्डेय पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये चण्डमुण्डवधो नाम सप्तमः। अथ अष्टमोऽध्यायः। ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृत्तां रहमित्येव विवावये भवानीम्। ॐ ऋषिर्वाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु चैत्येष्वसुरेश्वरः ततः कोपपराधीन चेतः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्यः षट्शीतिरुदायुधः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृतः अद्य सर्वबलैर्दैत्यः षट्शीतिरुदायुधः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृतः कोटिवीर्याणि 50 सुराणां कुलानि वै 100 कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालका दौर्हृदा मौर्या कालकेयास्तथा सुरः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासन निर्जगाम महासैन्य सहस्रैर्बहुरर्वृतः आयान्तं चण्डिकां दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणी गगनान्तरं ततः सिंहो महानाद मतिव कृतवान् नृप घण्टास्वनेन तन्नाद मम्बिका चोपबृंहयत् धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिग्वे विस्तारितानना तं निनादमुपसृत्य दैत्यसैन्यचतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवाय मरसिंहाना मतिवीर्यबलान्वितः ब्रह्मेशगुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथाभूषणवाहनं तद्वद्देव हि तच्छक्ति रसुरान् युद्धुमाययौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना युद्धुमव्याययौ दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाश्राङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्यययौ तत्र वाराहिं बिभ्रती तनुम्
नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्रासटाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रैस्तथैव सा ततः प्रवृत्तस्ताभिरासानो देवशक्तिभिः हन्यतामसुराः शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका सत्युरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिल मीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थितः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुज यूयं प्रयात पातालं यदि जीवितुमिच्छत बलावलेपादथ चेद् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवः पिशितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततः स ख्यातिमागता तेऽपि श्रुत्वा वचो देव्यः सर्वाख्यां तं महासुरा अमरसा पुरिता जग्मुर् यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सरशक्तिवृष्टिभिः ववर्षुरुद्धतामर्षास्तां देवी ममरारयः सा च तान् प्रणीतान् बाणान् शूलः शक्तिपरस्वधान् चिच्छेदलीलयद्मात धनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काली शूलपात विदारितान् खट्वाङ्गपोथिताश्चारिन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रुन् येन येन स्मधावती माहेश्वरि त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवः पेतुर्विदारितः पृथिव्यां रुधिरौगप्रवर्षिणः तुण्डप्रहारविध्वस्ता द्रष्टाग्रक्षतवक्षसः वाराहमूर्त्यान्यपतश्चक्रेण च विदारितः नखरविदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टः शैरसुरः शिवदूत्या विदूषितः पेतुः पृथिव्यां पतितांस्तांसखादाथ सा तदा इति मात्रे गणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेसुर्देवा रसैनिकः पलायनपरान् दृष्ट्वा दैत्यामात्रे गणार्दितान् युद्धुमव्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतस्तस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे सगदापाणि रिन्द्रशक्त्या महासुरः ततश्चैन्द्रीष्ववज्रेण रक्तबीजमताडयत् कुलीसेना हतस्यासु बहुशुस्रावशोणितं समुतस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमः यावन्तः पतितास्तस्य शरीरादक्त्रविन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवः शमं मातृभिरत्युग्र शस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जातः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास इन्द्रितमसुरेश्वरं वैष्णवी चक्रभिन्नस्य हृदि सस्रावशम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी वाराहि च तथाशिना
माहेश्वरि त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वा एवाहनः पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिविर्भुवि पपातयो वै रक्तौघस्तेनासञ्छतसोऽसुराः तैश्चासुरासृग्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत्ततो देवा भयमाजगमुरुत्तमं तान् वैष्णान् सुरान् दृष्ट्वा चण्डिका प्रहस्वत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्शस्त्रपातसम्भूतान् रक्तवेदुन् महासुरान् रक्तबिन्दोः प्रतिच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पश्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतम् मुखेन कालिजगृहे रक्तबीजस्य शोणितं ततो शावाजगानाथ गदया तत्र चण्डिकां न चास्य वेदनां चक्रे गदापातोल्पिकामपि तस्याः तस्य देहातु बहु शुश्रावशोणितं यतस्तस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता यस्या रक्तपातान् महासुरः ताश्चखादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसि वृष्टिभिः जघान रक्तबीदं तं चामुण्डापि तशोणितं शपपातमहे प्रेष्ठे शस्त्रसङ्घसमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रीदशा नृप तेषां मातृगणो जातो ननर्ता शृङ्गमदुद्धतः। ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये रक्तबीजवधो नामाष्टमः। अथ नवमोऽध्यायः। ध्यानम्। ॐ बन्धुष्ककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डै बिभ्राणमिन्दुसकलाभरणं त्रिनेत्र मर्धाम्बिके समनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषुचाहवे अन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधाव निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुरः सन्दष्टौष्टपुटः क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासिद् देव्या शुम्भनिशुम्भयो सर्वर्षमतीवोग्रं मेघयोरिववर्षतुः चिच्छेदास्तान् शरांस्ताभ्यां चण्डिका स्वसुरत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् आताडयन् मूर्ध्नि सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी सुरप्रेणासिमुत्तमं निशुम्भस्यासु चिच्छेद चर्मचाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिच्छेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां कोपाद्मातो निशुम्भोऽथ शूलं जग्राह दानवः आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गदां सोऽपि चिच्छेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता
ततः परशुहस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघै रपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकां सरथस्तस्तथा तिच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुल्यैर्व्याप्य शेषं बभौ नवः तमायान्तं समालोच्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुस्सहं पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवदविदायिना ततः सिंहो महानादैस्त्याजिते महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं ताडयत् कराभ्यां तान्निनादेन प्राक्स्वनास्ते तिरोहितः अट्टाट्टः शमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययु दुरात्मस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति बह्निकूटाभा सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिःश्वनो घोरो जितवान् वनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेद स्वसुरैरुग्रैः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्ध्वा शूलेनाभिजगानतं शतदाभ्यतो भूमौ मूर्छितोऽन्निपपातः ततो निशुम्भः सम्प्राप्य चेत्तनामात्तकार्मुकः आजगान शरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूना मयुतं धनुजेश्वरः चक्रायुधेन दितिजश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गार्तिनाशिनी चिच्छेद तानि चक्राणि सशोरैः सायकाशतान् ततो निशुम्भुवेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसेना समावृतः तस्यापतत एवासु गदां चिच्छेद चण्डिका खड्गेन सितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भममरार्दनं हृदि विव्याधशूलेन वेगाविद्धेन चण्डिकां भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत् ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्चखादोग्रं द्रंष्टाशुण्डशिरोधरान् असुरास्तास्तथा काली शिवदूती तथा परान् कौमारी शक्तिर्निर्भिन्ना केचिन्नेसुरमहासुरः ब्रह्माणी मन्त्रपूतेन त्वयनान्ये निराकृतः माहेश्वरी त्रिशूलेन भिन्नः पेतुस्तथा परे वाराही तुण्डघातेन केचित् चूर्णे कृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवः कृतः वज्रेण चैन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्विनेसुरसुरः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः। ॐ श्रीमार्कण्डेय पुराणे शावर्णिके मनवन्तरे देवी महात्म्ये निशुम्भवधो नाम नवमः अथ दशमोऽध्यायः ध्यानम्। ॐ उत्तप्तहेमरुचिरां रविचन्द्रवह्नि नेत्रां धनस्वरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ॐ ऋषिर्वाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव
शुम्भः क्रुद्धो ब्रवीद्वच निहन्यमानं निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपाददुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी। देव्युवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयां तस्या देव्यास्तनौ जग्मुयि रेकैवासीत् तदाम्बिका। देव्युवाच अहं विभूत्या बहुवीर्यः रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिर्वाच ततः प्रववृते युद्धं देव्यः शुम्भस्य चोभयो पश्यतां सर्वदेवानां मसुराणां सदारुणं सर्वर्षैः सितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तैर्युद्धमवुद्भूयः सर्वलोकभयङ्करम् दिव्यन्यस्त्राणि शतसो मुमुचे यान्यथाम्बिका भवञ्च तानि दैत्येन्द्रस्तत्प्रत्रिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भवञ्च तानि दैत्येन्द्रस्तत्प्रत्रिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भवञ्च लीलयैवोग्र हुङ्कारोच्चारणादिभिः। ततः सरस्वतीर्देवी माच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थितां। ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यानामाधिपेश्वर तस्यापतत एवासु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः सितैः बाणैर्चर्मचार्ककरामलम् हताश्वः स तदा दैत्यश्छिन्नधन्वा विशारथी जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत् तां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः दिव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभियतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उपत्य च प्रगृह्यच्छ्वैर्देवीं गगनमाथित तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिकाशः उपात्य भ्रामयामास चिच्छेपधरणीतले सचिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सगतासुः पपातोर्भ्यां देवी शूलाग्रवीक्षत चालयन् सकलान् पृथिवीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलं चाभवन्नवः उत्पातमेघाशोल्काये प्रागासंस्ते समं ययु सरितो मार्गवाहिन्यस्य तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयस्तथैवान्ये नृतुश्चाप्सरो गणाः बभूव पुण्यास्तथा वातः सुप्रबोभुद् दिवाकरः जजोल्लुश्चाग्नयः शान्ता शान्ता दिग्जनित्वस्वनः। ॐ श्रीमार्कण्डेय पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भवधो नाम दशमः अथ एकादशोऽध्यायः ध्यानम् ॐ बालारविद्युतिमिन्दुकिरीटां तुङ्गकूचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा
भीतिकरां प्रभजे भुवनेशिम्। ॐ ऋषिर्वाच देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरा बह्निपुरोगमास्तां कात्यायनीं तुष्टुभुरिष्टलाभाद् विकासि वक्त्राब्ज विकासिताशा। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य। आधारभूता जगतस्त्वमेका महिस्वरूपेण यतः स्थितासि आपां स्वरूपस्थितया त्वयैत दाभ्ययते कृत्स्नमलङ्घ्यवीर्ये। त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतु। विद्याः समस्तास्तव देवी वेदा स्त्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवी वेदाः स्त्रियः समस्तः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरा परोक्तिः। सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तु परमोक्तयः। सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तुते। कालकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्वपरतौ शक्ते नारायणि नमोऽस्तुते। सर्वमाङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमहे नारायणि नमोऽस्तुते। शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। हंसयुक्तविमानस्ते ब्रह्माणी रूपधारिणि कौशाम्भाक्षरिके देवी नारायणि नमोऽस्तुते। त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते। मयूरकुकुटवृत्ते महाशक्तिधरे नगे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते। शङ्खचक्रगदाश्राङ्ग गृहीता परमायुधे प्रसिद्ध वैष्णवी रूपे नारायणि नमोऽस्तुते। गृहीतोग्रमहाचक्रे द्रंष्ट्रोद्धृत वसुन्धरे वाराहरूपिणे शिवे नारायणि नमोऽस्तुते। नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते। किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे सैन्द्रे नारायणि नमोऽस्तुते। शिवदूती स्वरूपेण हतदैत्य महाबले घोररूपे महारावे नारायणि नमोऽस्तुते। द्रंष्टाकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते। लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते। मेधे सरस्वती वरे भूति बाभ्रवि तामसी नियते त्वं प्रसिद्धेशे नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते। एतत्ते वदनं सौम्यं लोचनत्रय विभूषितं पातु नः सर्वभीतिभ्य कात्यायनि नमोऽस्तुते। ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतिर्भद्रकाली नमोऽस्तुते। येनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानिव। असुराश्रयगुवशा पङ्कचर्चितस्ते करज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम्। रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्याश्रयतां प्रयान्ति। एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैरनेकैर्बहुदात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या। विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च का त्वदन्या। मम तु गर्तेति महान्धकारे बिभ्राय मत्ते तदतीव विश्वम्। रक्षांसि यत्रोग्रविशागाश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम्। विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वम्। विश्वेश्ववन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्रा। देवी प्रसीद परपालनयनोरिभीतिर्नित्यं यथा सुरवधा ददुनैव सद्य। पापानि सर्वजगतं प्रशमं न यासु उत्पातपाकजनितां समहोपसर्गान्। प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामिड्डे लोकानां वरदा भव। देव्युवाच वरदाहं सुरगणा वरं यन्मनसेच्छत तं वृणुब्धं प्रयच्छामि जगदामुपकारकम्। देवाऊचु
सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। देव्योवाच वैवस्वतेन्तरे प्राप्ते अष्टाविंशतिमे युगे निशुम्भो निशुम्भश्चैवान्या बुत्पश्यते महासुरौ। नन्दोपगृहते जाता यशोदा गर्भसम्भवा ततस्थौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरोप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचितांस्तु दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचितान् महासुरान् रक्तादन्ता भविष्यन्ति दाढीकुसुमोपमः। ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्त्यो व्यहरिष्यन्ति सततं रक्तदन्तिकाम्। भूयश्च शतवार्षिक्या मनावृष्ट्या मनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययोनिजा। ततः सतेन नेत्राणां निरीक्षिष्यामि यन्मुनिं कीर्तयिष्यन्ति मनुजः शताचीमिति मां ततः। ततोऽहमखिलं लोकमात्मदेह समुद्भवैः भरिष्यामि सुरः शाकैरावृष्टेः प्राणधारकैः शाकं भरिति विख्यातिं तदा यस्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गामाख्यं महासुरम्। दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनस्साहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारकात् तदा मां मुनयः सर्वे स्तुष्यन्त्या नम्रमूर्तयः। भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधं करिष्यति तदाहं भ्रामरं रूपं कृत्वा संख्ये 61 पदं त्रैलोक्यसहितार्थाय वदिष्यामि महासुरं। भ्रामरिति च मां लोकास्तदा तुष्यन्ति सर्वतः। इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदा अवतीर्याहं करिष्याम्यरिसंशयम्। ओम श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्याः स्तुतिर्नामैकादशः। हरे नमः। अथ द्वादशोऽध्यायः ध्यानम्। ओम विद्युद्दाम समप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् धस्ताविरासेवितां हस्तैश्चक्रगदाशिखेटविशिखां चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ओम देव्योवाच एभिस्तवैश्च मां नित्यं तुष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्य संशयं। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद् वदं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। न तेषां दुष्कृतिं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्ट्यवियोजनम्। शत्रुतो न भयं तस्य दर्शितो वा न राजतः न शस्त्रानलतो यौघात् कदाचित् सम्भविष्यति। तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्यहीनं हि तत्। उपसर्गान् शेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयन् मम। यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजाया मग्निकार्य महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च। जानता जानता वापि बलिपूजां तथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या बह्नि होमं तथा कृतं। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्यश्रुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पतयश्वः पराक्रमं च युद्धेशे जायते निर्भयः पुमान्। रिपवः संशयं यान्ति कल्याणां चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां। शान्ति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम।
उपसर्गः समं यान्ति ग्रहपीडा सदारुणः दुःस्वप्नं च निवृदृष्ट्वं स्वस्वप्नमुपजायते बालग्राह विभूतानां बालानां शान्तिकारकं सङ्गातभेदे च निर्णां मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेवनाशनं सर्वं ममेतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सास्मिन् सकृत् सुचरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कृतनं मम युद्धे सुचरितं यन्मे दुष्टदैत्यनिवर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृतः ब्रह्मणा च कृतास्तात्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निः परिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्त्यो बध्यो वन्दगतोऽपि वा अघूर्णितो वा तेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वावाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्यते सङ्कटात् मम प्रभावात् सिंहाद्या दस्यवो वैरिणस्तथा दुरादेव पलायन्ते स्मरतश्चरितं मम तिसृवास इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्कः स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहितारयः दैत्याश्च देव्या निहते शुम्भेदेव रिपौयुधिः जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषः पातालमाययु एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं तयैतन्मुह्यते विश्वं शैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टां वृद्धिं प्रयच्छति व्याप्तं तयैतत्सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया शैवकाले महामारी शैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां शैवकाले सनातनी भैवकाले नृणां शैव लक्ष्मीर्वृद्धि प्रदागृहे शैवाभावे तथा लक्ष्मीर्विनाशयोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिधर्मे गति शुभाम्। ओम श्री मार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी महात्म्ये फलस्तुतिर्नाम 12। अथ 13 ध्यानम्। ओम बालार्कमण्डलां भासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिर्धारयन्तीं शिवां भजे। ओम ऋषिर्वाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विश्वमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं संशितव्रतं निर्वेणोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने संदर्शनार्थमम्बाया नदीपूलीन संस्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन्
तौ तस्मिन् पुलिने देव्यः कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगात्रा श्रीगुक्षितम् एवं समाराधयतो स्त्रीर्भिर्वर्षय्यतात्मनः परितुष्टा जगद्धात्री प्रत्यक्ष प्राह चण्डिकां देव्युवाच यत् प्रार्थते त्वया भूप त्वया च कुलनन्दन मतस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो वव्रे नृपो राज्यमविभ्रंशन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुं बलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममित्येहमिति प्राज्ञ सङ्गविच्युतिकारकम् देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपुनस्खलितं तव तत्रं भविष्यति मृतश्च भूयसं प्राप्य जन्मदेवाद् विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्धै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यमविष्टुता एवं देव्या वरं लब्ध्वा सुरताः क्षत्रियर्षवः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरताः क्षत्रियर्षवः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ॐ श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सुरथ वैश्ययोर्वरप्रदानं नाम 13